पादारविन्दशतकम् महिम्नः पन्तानं मदनपरिपन्थिप्रणयिनी प्रभुर्निर्णेतुं ते भवति यतमानोऽपि कथमः तथापि श्रीकाञ्ची विहृतिरसिके कोऽपि मनसः विपाकस्त्वत्पाद स्तुतिविधिषु जल्पाकयति मां गलग्राही पौरन्दरपुर वनिपल्लवरुचां धृतप्रातं यानाम् अरुणमगसामादिमगुरुः समिन्दे बन्धूक स्तबकसखयुद्ध्वादिशि दिशि प्रसर्पन् कामाक्ष्याः चरणकिरणानाम् अरुणिमा मराळीनां यान् अभ्यसन कलना मूलगुरवे दरिद्राणां त्राणाव्यतिकर सुर उद्यानतरवे तमस्काण्डप्रौढिप्रकटन तिरस्कारपटवे जनोऽयं कामाक्ष्याः चरणनलिनाय स्पृहयते वहन्तीं सैन्दूरीं सरणिम् अवनम्र अमरपुरी पुरन्द्री सीमन्ते कविकमलबालार्कसुषमा त्रयी सीमन्तिन्याः स्तनतटनिचोल अरुणपटी विभान्ति कामाक्ष्याः पदनलिनकान्तिर्विजयते प्रणम्रीभूतस्य प्रणयकलहत्रस्थमनसः स्मराराते चूडावियति ग्रहमेदीहि मकरः ययो सन्ध्यां कान्तिं वहति सुषमाभिश्चरणयोः तयोर्मे कामाक्ष्याः हृदयमपतन्त्रं विहरतां ययो पीठायन्ते विबुधमुकुटीनां पटलिका ययो सौदायन्ते स्वयमुदयबाजो बणितयः ययो दासायन्ते सरसिजभवाद्याचरणयोः तयोर्मे कामाक्ष्याः दिनमनुवरीवर्तु हृदयं नयन्ति सङ्कोचं सरसिजरुचं दिक्परिसरे सृजन्ति लौहित्यं नखकिरणचन्द्रार्धकचिता कवीन्द्राणां हृत्कैरव विकसन उद्योगजननी स्फुरन्ति कामाक्ष्याः चरणरुचिसन्ध्या विजयते विरावैर्माञ्जीरैः किमपि कथयन्तीव मधुरं पुरस्ताद् आनम्रे पुरविजयिनी स्मेरवदने वयस्या इव प्रौढा शिथिलयति या प्रेमकलह प्ररोहं कामाक्ष्याः चरणयुगली सा विजयते सुपर्वस्त्रीलोल अलखपरिचितं षट्पदकुलैः स्फुरत्लाक्षारागं तरुणतरणि ज्योतिररुणैः भृतं कान्ति अम्बोभिः विसृमरमरन्दैः सरसिजैः विदत्ते कामाक्ष्याः चरणयुगलं बन्धुपदवीं रजसंसर्गे अपि स्थितम् अरजसां एव हृदये परं रक्तत्वेन स्थितमपि विरक्त एकशरणम् अलभ्यं मन्दानां दददपि सदा मन्दगतितां विदत्ते कामाक्ष्याः चरणयुगम् आश्चर्यलहरीं जटालामञ्जीर स्फुरत् अरुणरत्न अंशुनिकरैः निषीदन्ति मध्ये नखरुचिजरी गाङ्गपयसाम् जगत्त्राणं कर्तुं मम जननि कामाक्षि नियतं तपश्चर्यां दत्ते तव चरणपातो जयुगली तुलाकोटिद्वन्द्व क्वणितमणित अभीतिवचसः विनम्रं कामाक्षि विसृमरमहः पाटलितयोः क्षणं विन्यासेन क्षपिततमसोः मेललितयोः पुनीयात्मूर्धानं पुरहर पुरन्द्री चरणयोः भवानी
निद्रुह्येतां भवनिबिडितेभ्यः मम मुहुः तमो व्यामोहेभ्यः तव जननि कामाक्षि चरणौ ययो लाक्षाबिन्दो स्फुरणधरणा दूर्जटिजटा कुटीरा शोणाङ्कं वहति बभूः येणाङ्ककलिका पवित्रीकुर्युः नः पदतलभुवः पाटलरुचः परागास्ते पाप प्रशमनधुरीणा परशिवे खणं लब्धुं येषां निजशिरसि कामाक्षि विवशाः वलन्तो व्यातन्वन्ति अहमहमिकां वासवमुखाः बलाकामालाभिः नखरुचिमयीभिः परिवृते विनम्रस्वर्णारी विकचकचकालाम्बुदकुले स्फुरन्तः कामाक्षी स्फुटदलितबन्धूकसुहृदः तटिल्ले कायन्ते तव चरणपादोजकिरणाः सराग सद्वेषः प्रसृमरसरोजे प्रतिदिनं निसर्गात् आक्रामन् विबुधजनमूर्धानमधिकं कथं कारं मातः कथय पदपद्मस्तव सतां नतानां कामाक्षी प्रकटयति कैवल्यसरणिं जपा लक्ष्मीशोणः जनितपरमज्ञाननलिनी विकासव्यासङ्गः विफलितजगज्जाड्यगरिमा मनःपूर्वाद्रिं मे तिलकयतु कामाक्षितरसा तमस्काण्डद्रोही तव चरणपाथोजरमणः नमस्कुर्मः प्रेङ्गत् मणिकटकनीलोत्पलमहः पयोदौरिङ्गद्भिः नखकिरणफेनैर्धवलिते स्फुटं कुर्वाणाय प्रबलचलदौर्वानलशिखा वितर्कं कामाक्ष्याः सततमरुणिम्ने चरणयोः शिवे पाशायेताम् अलगुनि तमक्कूपकुहरे दिन अधीशायेतां मम हृदयपाथोज विपिने नभो मासायेतां सरसकविता रीतिसरिती त्वदीयौ कामाक्षी प्रसृतकिरणौ देवि चरणौ निशक्तं श्रुत्यन्ते नयनमिव सद्वृत्तरुचिरैः समैर्जुष्टं शुद्धैः अधरमिव रम्यैर्द्विजगणैः शिवे वक्षो जन्म द्वितयमिव मुक्त आश्रितम् उमे त्वदीयं कामाक्षी प्रणतशरणं नौमि चरणं नमस्यासं सज्जन् नमुचि परिपन्ति प्रणयिनी निसर्गे प्रेङ्कोलत कुरलकुल काल अहि शबले न कच्छाया दग्ध उदधि पयसि ते वैद्रुमरुचां प्रचारं कामाक्षी प्रचुरयति पादाब्जसुषमा कदा दूरीकर्तुं कटुदुरितकाकोलजनितं महान्तं सन्तापं मदनपरिपन्थिप्रियतमे क्षणाते कामाक्षी त्रिभुवनपरितापहरणे पटीयां संलप्स्ये पदकमलसेवा अमृतरसं ययोः सान्द्यं रोचिः सततमरुणिम्ने स्पृहयते ययोः चान्द्रीकान्तिः परिपतति दृष्ट्वा नखरुचिं ययोः पाक उद्रेकं पिपठिषति भक्त्या किसलयं मृदिं नः कामाक्ष्याः मनसि चरणौ तौ तनुमहे जगत् न इदं परमिति परित्यज्य यतिभिः
कुश अग्रीयस्वान्तैः कुशलदिशनैः शास्त्रसरणौ गवेश्यं कामाक्षी ध्रुवम् अकृतकानां गिरिसुते गिरामैदं पर्यं तव चरणपद्मं विजयते कृतस्नानं शास्त्र अमृतसरसि कामाक्षि नितरां ददानं वैषद्यं कलितरसम् आनन्दसुदया अलङ्कारं भूमेः मुनिजनमनश्चिन्मयमहा पयोदेहे अन्तस्थं तव चरणरत्नं मृगयते मनोगेहे मोह उद्भव तिमिरपूर्णे मम मुहुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः विदत्तां कामाक्षी प्रसृमरतमो वञ्चनचणः क्षणार्धं सान्निध्यं चरणमणिद्विदीपः जननि ते कवीनां चेतोवत् नखररुचिसम्पर्कि विबुध स्रवन्ति श्रोतावत् पटुमुखरितं हंसकरवैः दिनारम्भ श्रीवत् नियतम् अरुणच्छायसुभगं मदन्तः कामाक्ष्याः स्वरतु पदपङ्गेरुहयुगं सदा किं सम्पर्कात् प्रकृतिकठिनैः नाकिमकुटैः तटैः निहाराद्रेः अधिकम् अणुना योगी मनसा विबिन्ते सम्मोहं शिशिरयति भक्तानपि दृशाम् अदृश्यं कामाक्षी प्रकटयति ते पादयुगलं पवित्राभ्याम् अम्ब प्रकृतिमृदुराभ्यां तव शिवे पदाभ्यां कामाक्षी प्रसवमभिभूतैः सचकितैः प्रवालैरम्बोजैः अपि च वनवासव्रतदशाः सदैव आरभ्यन्ते परिचरितनानाद्विजगणैः चिरादृश्या हंसैः कथमपि सदा हंससुलभं निरस्यन्ति जाड्यं नियतजडमद्य एकशरणम् अदोषव्यासङ्गा सततमपि दोषाप्तिमलिनं पयोजं कामाक्ष्याः परिहसति पादाब्जयुगली सुराणामानन्द प्रबलनतया मण्डनतया नखेन्दुज्योत्स्नाभिः विसृमरतमखण्डनतया पयोजश्रीद्वेष व्रतरततया त्वच्चरणयोः विलासः कामाक्षी प्रकटयति नैषाकरदशाम् स्थितिम्ना कान्तीनां नकरजनुषां पादनलिन चवीनां शोणिम्ना तव जननि कामाक्षि नमने लभन्ते मन्दार ग्रथित नवबन्धूककुसुम स्रजां सामीचीन्यं सुरपुरपुरन्द्रीकचभराः स्फुरन्मध्ये शुद्धे नखकिरणदुग्धाब्धिपयसां वहन्नब्जं चक्रं धरमपि च लेखात्मकतया श्रितो मात्स्यं रूपं श्रियमपि ददानः निरुपमां त्रिधामा कामाक्ष्याः पदनलिननामा विजयते नखश्रीसन्नद्ध स्तबकनिचितः स्वैच्छकिरणैः पिशङ्गैः कामाक्षी प्रकटित लसत्पल्लवरुचिः सतां गम्यः शङ्के सकलफलदाता सुरतरुः त्वदीयपादो अयं तुहिनगिरिराजन्यतनये वषट्कुर्वन् माञ्जीर ज कलकलैः कर्मलहरी
हवींषि प्रोदण्डं ज्वलति परमज्ञानदहने महीयान् कामाक्षि स्फुटमहसि जोहोति सुधियां मनोवेद्यां मातः तव चरणयज्वा गिरिसुते महामन्त्रं किञ्चित् मणिकटकनादैः मृदुजपन् क्षिपन्दिक्षु स्वच्छं न करुचिमयं भास्मनरजः नथानां कामाक्षि प्रकृतिपटुरुच्चाट्य ममता पिशाचीं पादो अयं प्रकटयति ते मान्त्रिकदशाम् उदीते बोधेन्दौ तमसि नितरां जग्मुषि दशां दरिद्रां कामाक्षि प्रकटम् अनुरागं विदधति सितेन आच्छाद्य अङ्गं न करुचि पटेन अङ्घ्रियुगली पुरन्द्री ते मातः स्वयम् अभिसरति इव हृदयं दिनारम्भः सम्पत् नलिन विपिनानाम् अभिनवः विकासो वासन्तः सुखविपिकलोकस्य नियतः प्रदोषः कामाक्षि प्रकटपरमज्ञानशशिनः चकास्ति त्वत्पाद स्मरणमहिमा शैलतनये धृतच्छायं नित्यं सरसिरुह मैत्रीपरिचितं निदानं दीप्तीनां निखिलजगतां बोधजनकं मुमुक्षूणां मार्ग प्रतनपटुकामाक्षि पदवीं पदं ते पादङ्गीं परिकलयते पर्वतसुते शनैस्तीर्त्वा मोह अम्बुधिम् अथ सम् आरोढुं मनसः क्रमात् कैवल्याख्यं सुकृतिसुलभां सौधवलभीं लभन्ते निःश्रेणीमिव झटिति कामाक्षि चरणं पुरश्चर्याभिस्ते पुरमतन सीमन्तिनी जनाः प्रचण्ड आर्तिक्षोभ प्रमथनकृते प्रातिभसरित् प्रवाह प्रोदण्डीकरण जलदाय प्रणमतां प्रदीपाय प्रौढे भव तमसि कामाक्षि चरण प्रसाद उन्मुख्याय स्पृहयति जनो अयं जननि ते मरुद्भिः संसेव्या सततमपि चाञ्चल्यरहिता सदा अरुण्यं यान्ति परिणति दरिद्राण सुषमा गुण उत्कर्षात् मञ्जीरज कलकलैः तर्जनपटुः प्रवालं कामाक्ष्याः परिहसति पादाब्जयुगली जगत् रक्षा दक्षा जलजरुचिशिक्षा पटुतरां सुरैनं या रम्या सततमभिगम्या बुधजनैः द्वयी लीलालोला श्रुतिसुषुरपालादिमुकुटी तटी सीमा दामा तव जननि कामाक्षि पदयोः गिरां दूरौ चोरौ जडिमतिमिराणां कृतजगत् परित्राणौ शोणौ मुनिहृदयलीला एकनिपुणौ नखैस्मेरौ सारौ निगमवचसां खण्डितभव ग्रह उन्मादौ पादौ तव जननी कामाक्षि कलये अविश्रान्तं पङ्कं यदभिकलयन् यावकमयं निरस्यन् कामाक्षि प्रणमनजुषां पङ्कमखिलं तुलाकोटिद्वन्द्वं दददपि च गच्छन्नतुलतां गिरामार्गं पादो गिरिवरसुते लङ्घयति ते प्रवालं सव्रीडं विपिनविवरे वेपयति या स्फुरद्लीलं बालातपम् अधिकबालं ददति या रुचिं सान्द्यां वन्द्यां विरचयति या वर्धयतु सा शिवं मे कामाक्ष्याः पदनलिनपाटल्यलहरी किरञ्ज्योत्स्ना रीतिं
नखमुखरुचां हंसमनसां विधन्वानप्रीतिं विकचदारुण अम्बोरुकरुचिः प्रकाशश्रीपादः तव जननि कामाक्षि तनुते शरत्कालप्रौढिं शशिशकलचूडा प्रियतमे नखाङ्कुरस्मेर द्युतिविदति गङ्गाम्बसि सुखं कृतस्नानं ज्ञानामृतम् अमलमास्वाद्य नियतम् उदञ्जत्माञ्जीर स्वर्णमणिद्वीपे मम मनः मनोज्ञे कामाक्ष्याः चरणमणिहर्म्ये विहरतां भवाम्बोधौ नौकां जडिमविपने पावकशिखाम् अमर्त्ये इन्द्रादीनाम् अधिमुकुटम् उत्तं सकलिकां जगत्तापज्योत्स्नाम् अकृतकवचः पञ्जरपुटे शुकस्त्रीं कामाक्ष्या मनसि कलये पादयुगलीं परात्मप्राकाश्य प्रतिफलनचुञ्चुः प्रणमतां मनोज्ञत्वत्पादः मणिमुकुरमुद्रां कलयते यदीयां कामाक्षी प्रकृतिमसृणाः शोधकदशां विधातुं चेष्टन्ते बलरिपुवधूटीकचबराः अविश्रान्तं तिष्ठन् अकृतकवचः कन्दरपुटी कुटीरान्तप्रौढं नखरुचिसठालीं प्रकटयन् प्रचण्डं कण्डत्वं नयतु मम कामाक्षि तरसा तमो वेतण्डेन्द्रं तव चरण कण्ठीरवपतिः पुरस्तात् कामाक्षी प्रचुररसम् आकण्डलपुरी पुरन्द्रीणां लास्यं तव ललितम् आलोक्य शनकैः नखश्रीभिः स्मेर बहुवितनुते नूपुररवैः चमत्कृत्या शङ्के चरणयुगली चाटुरचनाः सरोजं निन्दन्ति नखकिरणकर्पूरशिशिरा निषिक्ता मारारेः मुकुटशशिरेखा हिमजलैः स्फुरन्ति कामाक्षी स्फुटरुचिमये पल्लवचये तव आदत्ते मैत्री पथिकसुदृशा पादयुगली नथानां सम्पत्तेः अनवरतमाकर्षणजपः प्ररोहत् संसार प्रसरगरिम स्तम्भनजपः त्वदीय कामाक्षी स्मरहर मनोमोहनजपः पठीयात् न प्रायात् पदनलिनमञ्जीरनिनदः वितन्वीतानाते मम शिरसि कामाक्षि कृपया पदाम्बोजन्यासं पशुपरिभ्रड प्राणदयिते पिबन्तो यन्मुद्रां प्रकटम् उपकम्पा परिसरं दृशानानाद्यन्ते नलिनभवनारायणमुखाः प्रणाम उद्यत बृन्दारक मुकुट मन्दारकलिकां विलोलल्लोलम्ब प्रकरमय धूम प्रचुरिमा प्रदप्त पादाब्जद्युतिभितति पाटल्यलहरी कृशानुः कामाक्ष्याः मम दहतु संसार विपिनं बलच्छश्रीरुक्षाधिप शशिसदृच्छैः नवनकैः जिगृच्छुः दक्षत्वं सरसिरुह भिक्षुत्वकरणे क्षणात् मे कामाक्षी चपितभवन संक्षोभगरिमा वचो वै चक्षण्यं चरणयुगले पक्ष्मलयतात् समन्तात् कामाक्षी क्षततिमिरसन्तानसुभगान् अनन्ताभिः बाभिः दिनमनुदिगन्तान् विरचयन् अहन्ताया हन्ता मम जडिम
दन्तावळहरिः विविन्तां सन्तापं तव चरणचिन्तामणिरसौ ददानो भास्वत्ताम् अमृतनिलयः लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुः मातस्तव चरणपद्मो विजयते नयन्तीं दासत्वं नलिनभवन्मुख्यान् असुलभ प्रदानादीनानाम् अमरतरो दौर्भाग्यजननी जगज्जन्म क्षेमक्षयविदिषु कामाक्षि पदयोः दुरीणां ईष्टे कः तव बणितुम् अहो पुरुषिका जनो अयं सन्तप्तः जननि भवच्छण्डांशुकिरणैः अलब्ध्वा एकं शीतं कणमपि परज्ञानपयसः तमो मार्गे पन्ताः तव जडिति कामाक्षि शिशिरां पदाम्बोजच्छायां परमशिवजाये मृगयते जगति अम्ब श्रीमद् नखकिरणचीनांशुकमयं वितानं बिभ्राणे सुरमुकुटसङ्घट्टमसृणे निज आरुण्यक्षौम आस्तरणवती कामाक्षि सुरभा बुधैः संवित् नारी तव चरणमाणिक्यभवने प्रतीमः कामाक्षि स्फुरिततरुण आदित्यकिरण श्रियो मूलद्रव्यं तव चरणम् अद्रीन्द्रतनये सुरेन्द्र आशाम् आपूरयति यदसौ द्वान्तम् अखिलं दुनीते दिग्भागान् अपि च महसा पाटलयते महाभाष्यव्याख्या पटुशयनम् आरोपयति वा स्मरव्यापार ईर्ष्या पिशुननिटिलं कारयति वा द्विरेफाणाम् अध्यासयति सततं वा अधिवसतिं प्रणम्रान् कामाक्ष्याः पदनलिनमाहात्म्यगरिमा विवेक अम्बस्रोतः स्नपनपरिपाटी शिशिरिते समीभूते शास्त्रस्मरण हलसङ्कर्षणवशात् सतां चेतक्षेत्रे वपति तव कामाक्षि चरणौ महासंवित्सस्य प्रकरवरबीजानि गिरिसुते ददानो मन्दार स्तबकपरिपाटीं नकरुचा वहन् दीप्ता शोणाङ्ग लिभिः अपि चाम्पेयकलिका अशोक उल्लासं नः प्रचरयतु कामाक्षि चरणे विकासी वासन्तः समय इव ते शर्वदयिते नकांशु प्राचुर्य प्रसृमरमराळ आळिदवळः स्फुरन्मञ्जीर उद्यन् मरकतं महः शैवलयुतः भवत्या कामाक्षि स्फुटचरणपाटल्यकपटः न दशोणाभिक्यः नगपतितनूजे विजयते दुनानं पङ्कौगं परम् असुलभं कण्टककुलैः विकासव्यासङ्गं विदधदपराधीनम् अनिशम् न केन्दुज्योत्स्नाभिः विशदरुचि कामाक्षि नितराम् असामान्यं मन्ये सरसिजमिदं ते पदयुगम् करीन्द्राय द्रुह्यति अलसगति लीलासु विमलैः पयोजैर्मात्सर्यं प्रकटयति कामं कलयते पताम्बोजद्वन्द्वं तव तदपि कामाक्षि हृदयं मुनीनां शान्तानां कथम् अनिशमस्मै स्पृहयते निरस्ता शोणिम्ना चरणकिरणानां तव शिवे समिन्दाना सन्ध्यारुचिः अचलराजन्यतनये असामर्थ्याद्येनं परिभवितुम् एतत् समरुचां सरोजानां जाने मुकुलयति शोभां प्रतिदिनम्
उपादिच्छत् दाक्ष्यं तव चरणनामा गुरुः असौ मराळानां शङ्के मसृणगतिलालित्य शरणौ अतस्ते निस्तन्द्रं नियतम् अमुना सख्यपदवीं प्रपन्नं पातोजं प्रतिददति कामाक्षि कुतुकं ददानै संसर्गं प्रकृतिमलिनैः षट्पदकुलैः द्विजादिशश्लाघा विदिशु विददद्भिः मुकुलता रजोमिश्रैर्पद्मैः नियतमपि कामाक्षिपदयोः विरोधस्ते युक्तः विषमशरवैरिप्रियतमे कवित्वश्रीमिश्रीकरणनिपुणौ रक्षणक्षणौ विपन्नानां श्रीमद् नलिनमसृणौ शोणकिरणौ मुनीन्द्राणामन्तःकरण शरणौ मन्दसरणौ मनोज्ञौ कामाच्याः दुरितहरणौ नौमि चरणौ परस्मात् सर्वस्मादपि च परयोः मुक्तिकरयोः नखश्रीषु ज्योत्स्ना आकुलिततुलयोः ताम्रलतयोः निलीये कामाक्ष्याः निगमनुतयोः नाकिनतयोः निरस्तप्र उन्मीलत् नलिनमदयोः एव पदयोः स्वभावात् अन्योन्यं किसलयम् अपि इदं तव पदं मृदिम्ना शोणिम्ना भगवति ददाते सदृशता वने पूर्वस्य इच्छा सततमवने किं तु जगता परस्य इत्थं भेदः स्फुरति हृदि कामाक्षि सुधिया कथं वाचालो अपि प्रकटमणिमञ्जीरनिनदैः सदैव आनन्द आर्द्रान् विरचयति वाचं यमजनान् प्रकृत्या ते शोणच्छवि अपि च कामाक्षि चरणो मनीषा नैर्मल्यं कथमिव नृणां मांसलयते चलतृष्णा वीची परिचलन पर्याकुलतया मुहुर्भ्रान्तस्थ अन्तः परमशिव वामाक्षि परवान् तितिषुः कामाक्षि प्रचुरतर कर्माम्बुदिम् अमुं कदा अहं लप्स्येते चरणमणिसेतुं गिरिसुते विशुष्यन्त्यां प्रज्ञासरिति दुरितग्रीष्मसमय प्रभावेण क्षीणे सति मम मनः केकिनिषुचा त्वदीयः कामाक्षि स्फुरितचरण अम्बोधमहिमा नभो मास आटोपं नगपतिसुते किं न कुरुते विनम्राणां चेतो भवन बलबीसीं निचरण प्रदीपे प्राकाश्यं ददति तव निर्धूततमसि असीमा कामाक्षि स्वयं अलघु दुष्कर्मलहरी विगूर्णन्ति शान्तिं शलभपरिपाटीव भजते विराजन्ति शुक्तिः नखकिरणमुक्तामणिततेः विपत्पातो राशौ तरिरपि नराणां प्रणमतां त्वदीयः कामाक्षि ध्रुवम् अलघु भववने मुनीनां ज्ञानाग्नेः अरणिः अयम् अग्रिविजयते समस्तैः संसेव्यः सततमपि कामाक्षि विबुधैः स्तुतो गन्धर्वस्त्री सुललित विपञ्ची कलरवैः भवत्या बिन्दानः भवगिरिकुलं जृम्भिततमः बलद्रोही मातः चरणपुरुहूतो विजयते वसन्तं भक्तानामपि मनसि नित्यं परिलसत् घनच्छायापूर्णं शुचिमपि नृणां तापशमनं न केन्दुज्योत्स्नाभिः शिशिरमपि पद्मा उदयकरं नमाम कामाक्ष्याः चरणमधिक आश्चर्यकरणं
कवीन्द्राणां नानाभणितिगुणचित्रीकृतवचः प्रपञ्चव्यापार प्रकटनकलाकौशलनिधिः अदः कुर्वन्नब्जं सनकभृगुमुख्यैः मुनिजनैः नमस्य कामाक्ष्याः चरणपरमेष्टि विजयते भवत्या कामाक्षी स्फुरितपदपङ्केरुहभुवां परागाणां पूरैः कलङ्कव्यतिकरैः नतानाम् आमृष्टे हृदयमुकुरे निर्मलरुचि प्रसन्ने निःशेषं प्रतिफलति विश्वं गिरिसुते तवत्रस्तं पादात् किसलयम् अरण्य अन्तरमगात् परं रेखारूपं कमलममुमेव आश्रितमभूत् जितानां कामाक्षी द्वितयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निज रिपोः गृहीत्वा याथार्थ्यं निगमवचसां देशिककृपा कटाक्ष अर्कज्योतिः शमितममता बन्धतमसः यतन्ते कामाक्षी प्रतिदिवसम् अन्तर्द्रढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः जडानामपि अम्ब स्मरणसमये त्वच्चरणयोः भ्रमन्मन्तर्क्ष्माभृत् कुमुगुमिता सिन्धुप्रतिभटाः प्रसन्ना कामाक्षी प्रसवम् अधरस्पन्दनकलाः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वा बणितयः वहन्नपि अश्रान्तं मधुरनिनदं हंसकमसौ तमेवादः कर्तुं किमिव यतते केलिगमने भवस्य एव आनन्दं विदधत्यपि कामाक्षिचरणोः भवत्या तद्रोहं भगवति किमेवं वितनुते यदत्यन्तं ताम्यति अलसगति वार्तासु अपि शिवे तदेतत् कामाक्षी प्रकृतिमृदुलं ते पदयुगं किरीटैः सङ्घट्टं कथमिव सुरवोगस्य सखते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते मनोरङ्के मत्खे विबुधजनसम्मोदजननी सरागव्यासङ्गं सरसम मृदुसञ्चारसुभगा मनोज्ञा कामाक्षी प्रकटयतु लास्यप्रकरणं रणन्मञ्जीराते चरणयुगले नर्तकवधूः परिष्कुर्वन्मातः पशुपतिकपर्दं च विषये विपराचां हृत्पद्मं परमबणितीनां च मकुटं भवाक्ये पातोदौ परिहरतु कामाक्षि ममता पराधीनत्वं मे परिमुषिता पातोज महिमा प्रसूनै सम्पर्कात् अमरतरुणी कुन्तलभवैः अभीष्टानां दानात् निशमपि कामाक्षि नमता स्वसङ्गात् कङ्केलिप्रसवजनकत्वेन च तव त्रिधा दत्ते वार्तां सुरभिरिति पादो गिरिसुते महामोहस्तेन व्यतिकरभयात् पालयति यः विनिक्षिप्तं स्वस्मिन् मुनिजनमनोरत्नम् अनिशम् सरागस्य उद्रेकात् सततमपि कामाक्षितरसा किमेवं पादो असौ किसलयरुचिं चोरयति ते सदा स्वादुङ्कारं विषयलहरी शालिककणिकां समास्वाद्य श्रान्तं हृदयशुकपोतं जननि ते कृपाजाले फाले क्षणमहिषी कामाक्षिरवसात् गृहीत्वा रुन्दिताः तव पदयुगे पञ्जरपुटे
दुनानं कामाक्षी स्मरणलवमात्रेण जडिमज्वरप्रौढिं गूढस्थिति निगमनैकुञ्जकुकरे अलभ्यं सर्वेषां कतिचन लभन्ते सुकृतिनः चिरादन्विष्यन्तः तव चरणसिद्धौषधम् इदम् रणन्मञ्जीराभ्यां ललितगमनाभ्यां सुकृतिनां मनोवास्तव्याभ्यां मतिततिमिराभ्यां नकरुचा निदेयाभ्यां पत्या निजशिरसि कामाक्षि सततं नमस्ते पादाभ्यां नलिनमृदुलाभ्यां गिरिसुते सुराघे राखेन्दुप्रतिनिधिमुखे पर्वतसुते चिरालभ्ये भक्त्या शमदनजनानां परिषदा मनोभृङ्गः मत्कः पदकमलयुग्मे जननि ते प्रकामं कामाक्षी त्रिपुरहर वामाक्षि रमतां शिवे संवित्पाशैः शशिशकलचूडप्रियतमे शनैर्गत्या गत्या जितमदगजेन्द्रे सुरवर इवे गिरिसुते यतन्ते सन्तः ते जननि चरण आलानयुगले सदा बद्धुं चित्त प्रमदकरियूथं दृढतरम् यशस्सूते मातः मधुरकवितां पक्ष्मलयते श्रियं दत्ते चित्ते कमपि परिपाकं प्रतयते सतां पाशग्रन्थिं शिथिलयति ते किं न कुरुते प्रपन्ने कामाक्ष्याः प्रणितिपरिपाटी चरणयोः मनीषा माहेन्द्रीं ककुबिव सदां कामपि दशां प्रदत्ते कामाक्ष्याः चरणतरुणादित्यकिरणः यदीये सम्पर्के धृतरसमरन्दा कवयतां परिपाकं दत्ते परिमलवती सूक्तिर्नलिनी पुरा मारारातिः पुरम् अजयत् अम्ब स्तवशतैः प्रसन्नायां यस्य त्वयि तुहिन शैलेन्द्रतनये पदं तत् कामाक्षी स्फुरतु तरसा कालसमये समायाते मातः मम मनसि पादाब्जयुगली पदद्वन्द्वं मन्दं गतिषु निवसन्तं हृदि सतां गिराम अन्ते भ्रान्तं कृतकरहितानां परिबृढे जनानाम् आनन्दं जननि जनयन्तं प्रणमतां त्वदीयं कामाक्षी प्रतिदिनमहं नौमि विमलम् इदं यः कामाक्ष्याः चरणनलिनस्तोत्रशतकं जपेत् नित्यं भक्त्या निखिल जगद् आह्लादजनकम् स विश्वेषां वन्द्यः सकलकविलोक एकतिलकः चिरं भुक्त्वा भोगान् परिणमति चिद्रूपकलया पादारविन्दशतकं सम्पूर्णम्।